श्रीमदमरसिंहाविरचितं नाम लिङ्गानुशासनं नाम अमरकोशः। अथ प्रथमकाण्डम्। मङ्गलाचरणं। यस्य ज्ञानदया सिन्धोरगादस्यानघा गुणाः सेव्यतामक्षयो धीरा शश्रिये चामृताय च। समारित्यानि तन्त्राणि संक्षिप्ते प्रतिसंस्कृतैः सम्पूर्णमुच्यते वर्गैर्नामलिङ्गानुशासनम्। प्रायशो रूपभेदेन साहचर्याच्च कुत्रचित् त्रिपुंनपुंसकं नेयं तद्विशेषविधे क्वचित्। भेदाख्यानाय न द्वन्द्वो नैकशेषो न सङ्करा कृतोऽत्र भिन्नलिङ्गानामनुक्तानां क्रमादृते। त्रिलिङ्ग्यां त्रिष्विति पदं मिथुने तु द्वयोरिति निषिद्धलिङ्गं शेषार्थं तन्ताथाधीनपूर्वभाक्। अथ स्वर्गवर्गः। स्वरव्ययं सुरगणाका त्रिदिवत्रिदश्वालया सुरलोको द्वयो दिवो द्वे स्त्रियां क्लीबे त्रिविष्टपम्। अमरानिज्जरा देवास्त्रिदशा विबुधासुराः सुपर्वाणः सुमनसस्त्रिदिवेशा दिवौकसः। आदितेया दिविषदो लेखा अतिथिनन्दना आदित्या ऋभवो स्वप्ना अमर्त्या अमृतान्धसा। बर्हिर्मुखा क्रतुवचो गीर्वाणा दानवार्या वृन्दारका दैवतानि पुंसि वा देवता स्त्रियाम्। आदित्या विश्ववसवस्तुषिता भास्वरानिलाः महाराजिकसाध्याश्च रुद्राश्च गणदेवता। विद्याधरोऽप्सरो यक्षरक्षो गन्धर्वकिन्नराः पिशाचो गुह्यकः सिद्धो भूतोऽमी देवयोनयः। असुराद्यैतदेतेया धनुजेन्द्रारिदानवाः शुक्रशिष्यादितिसुता पूर्वदेवाः सुरद्विषः। सर्वज्ञः सुगतो बुद्धो धर्मराजस्तथागतः समन्तभद्रो भगवान् मारीचिर्लोकजिज्जिनः। षड्विज्ञो दशबलो द्वैवादिविनायका मुनीन्द्रः श्रीगणः शास्ता मुनिः शाक्यमुनिस्तु यः। स शाक्यसिंहस्य सर्वार्थसिद्धिश्चोदनिःशसा गौतमश्चार्कबन्धुश्च मायादेवीसुतश्च सा। ब्रह्मात्मभूः सुरज्येष्ठा परमेष्ठी पितामहा हिरण्यगर्भो लोकेशः स्वयम्भूश्चतुरानना। धाताब्जो निर्धृनो विरिञ्चि कमलासना स्रष्टा प्रजापतिर्वेदा विधाता विश्वषड्विधिः। नाभिजन्मानजः पूर्वो निधनः कमलोद्भवाः सदानन्दो रजोमूर्तिः सप्तगोहंसवाहनः। विष्णुर्नारायणः कृष्णो वैकुण्ठो विष्टरश्रवाः दामोदरो ऋषिकेशः केशवो माधवस्वभूः। दैत्यारिपुण्डरीकाक्षो गोविन्दो गरुडध्वजः पीताम्बरोऽच्युतशार्ङ्गिर्विष्वक्सेनो जनार्दनः। उपेन्द्र इन्द्रावरजश्चक्रपाणिश्चतुर्भुजः पद्मनाभो मधुरिपुर्वासुदेवस्त्रिविक्रमः। देवकीनन्दनः शौरिः श्रीपतिः पुरुषोत्तमः वनमाली बलिध्वंसी कंसारातिरधोक्षजः। विश्वम्भरकेटभजिद् विदुःश्रीवत्सलाञ्छनः पुराणपुरुषो यज्ञपुरुषो नरकान्तकः। जलशायी विश्वरूपो मुकुन्दो मुरमर्दनः वसुदेवो सजनकः स एवानकदुन्दुभिः। बलभद्रः प्रलम्बघ्नो बलदेवोऽच्युताग्रजः रेवतीरमणो रामः कामपालो हलायुधः। नीलाम्बरो रोहिणेयस्तालाङ्को मुसलीहली सङ्कर्षणस्थिरपाणि कालिन्दी भेदनो बला। मदनो मन्मथो मारा प्रद्युम्नो मीनकेतना गन्धर्पो दर्पको नङ्गा कामपञ्चरश्मराः। शम्बरारेण्यमनिशिजः कुसुमेषुररण्यजाः पुष्पधन्वा रतिपतिर्मकरध्वजात्मभुः। अरविन्दमशोकं चूतं च नवमल्लिका नीलोत्पलं च पञ्चैते पञ्चबाणससायका। उन्मादनस्तापनश्च शोषणस्तम्भनस्तथाः सम्मोहनश्च कामस्य पञ्चबाणा प्रकीर्तिता। ब्रह्मासुरश्वकेतुः स्यात् अनिरुद्धा उषापतिः लक्ष्मी पद्मालया पद्मा कमला श्रीहरिप्रिया। इन्दिरा लोकमाता मा क्षीरोदतनया रमा भार्गवी लोकजननी क्षीरसागरकन्यका। शङ्खो लक्ष्मीपते पाञ्चजन्यं चक्रं सुदर्शनम् कौमोदकी गदा खड्गो नन्दकः कौस्तुभो मणिः चापरशार्ङ्गिर्मुरारेस्तु श्रीवत्सो लाञ्छनं स्मृतम्। अश्वाचिशेभ्यसुग्रीवा मेघपुष्पबलाहका सारथिर्दारको मन्त्री हृद्वचनुचो गदा। गरुत्मान् गरुताक्षार्यो वैनतेय खगेश्वरा नागान्तको विष्णुरथः सुपर्णः पन्नगाशनः। शम्भुरीशः पशुपतिः शिवशूली महेश्वरा। ईश्वर सर्वेशान शङ्करचन्द्रशेखर भूतेश खण्डपरिशो गिरिशो गिरिशो मृडा मृत्युञ्जयः कीर्तिवासा पिनाकी प्रमथाधिपः उग्रकपर्दी श्रीकण्ठः श्रीकण्ठकपालभृत् वामदेवो महादेवो विरूपाक्ष त्रिलोचना कृशानुरेताः सर्वज्ञो दुर्जटिर्नीललोहितः हरस्मरो हरो वर्गस्त्र्यम्बकस्त्रिपुरान्तकः गङ्गाधरो अन्धकरिपु क्रतुध्वंसी वृषभध्वजः व्योमकेशो भवो भीमा स्थाणु रुद्रुमापतिः अहृबुध्न्योऽष्टमूर्तिश्च गजारिश्च महानट कपर्दोऽस्य जटाचूटा पिनाको जगवं धनो परमथा शिहुः पार्षदा ब्राह्मीत्याद्यास्तु मातरा ब्राह्मीर्माहेश्वरी चैव कौमारी वैष्णवी तथा वाराही च तथेन्द्राणी चामुण्डा सप्तमातरा विभूतर्भूतरेश्वर्यं मणिमादिकमष्टधा अनिमा महिमा चैव गरिमा तथा प्राप्तिर्प्राकाममीश्वित्वं वशित्वं चाटसिद्धयाः उमः कात्यायनी गौरी काली हेमवतीश्वरी शिवा भवानी रुद्राणि सर्वाणि सर्वमङ्गला अपर्णा पार्वती दुर्गा मृणानी चण्डिकाम्बिकाः आर्या दाक्षायिणी चैव गिरिजा मेनकात्मजा करममोटी तु चामुण्डा चरममुण्डाश्चर्चिकाः विनायको विघ्नराजा द्वैमातृगणाधिपाः अप्येकदन्त हेरम्बा लम्बोदर्गजानना कार्तिकेयो महासेना षड्जन्मा षडाननः पार्वतीनन्दनस्कन्दा सेना निरग्निबुर्गुहा बाहुलेयस्तारकाजिद्विशाखशिखिवाहना षाण्मातृः शक्तिधरः कुमारक्रोञ्चिदारणः शृङ्गी भृङ्गी नन्दिको नन्दिकेश्वरः कर्ममोटी तु चामुण्डा चर्ममुण्डाच्चर्चिकाः इन्द्रो मरुत्वानमघवा बिडोजापाकशासना वृद्धशवासुनासीरा पुरुहूता पुरुन्दरः जिष्णुर्लेखरषभाः शक्रा शतमन्युर्दिवस्पतिः सुत्रामा गोतविद्वज्री वासवो वित्रहा वृषा वास्तोष्पतिः सुरपतिर्बलाराधिः शचीपतिः जम्बभेदी हरिहया स्वाराणुमुत्सूदनाः सङ्क्रद्धनोः तुष्यवना तुराशानमेघवाहना आखण्डलः पुलोमया शशीन्द्राणी नगरी त्वमरावती हय उच्चैषवासूतो मातृर्नन्दनं वरं स्यात्प्रसादो वै जयन्तो जयन्तापाकशासिनी ऐरावतो अभ्रमातङ्गै रावणाभ्रमुल्वल्लभाः राधनी वज्रमस्त्री स्यात् कुलु शम्प्युदरं पवेः शतकोटीश्वरो शम्भो दम्भोलिर्शनिद्योः व्योमयानं विमानोऽस्त्री नारदाद्याश्वरस्य स्यात् सुधर्मा देवसभा पीयूषममृतं सुधा मन्दाकिनी व्यद्गङ्गा सुनदी सुरदीर्घिका मेरुः समेरुर्हेमाद्रिरत्नसानुसुरालयाः पञ्चैतदेवतरवो मन्दारः पारिजातका सन्तानकल्पवृक्षश्च पुंसि वाहरिचन्दनं सनत्कुमारो वैधात्रा सर्वेद्याश्वनीशतोः नासत्यावश्वनो वाश्वनेयौ च ताहो स्त्रियां बहुष्वप्सरसः सर्वेष्या उर्वशीमुखाः घृताची मेनकारम्बा उर्वशी च तिलोत्तमा सुकेशी मञ्जुघोषाद्या कथ्यन्ते अप्सरसो बुधैः। हाहाहूहूच्यैवमाद्या गन्धर्वास्त्रिवौकसाम् अग्निर्वैश्वानरो वह्निर्वीतिहोत्रो धनञ्जया कृपीटयो निर्जननो जातवेदास्तु नूनपात् बर्हिः कृष्णमर्त्मा शोचिष्केशा उचर्बुदाः आश्रयाशो बृहद्भानुकृशानुपावको नला रोहिताश्वो वायुसखा शिखावानासुषक्षणीः हिरण्यरेताहुतभुग्दहनो हव्यवाहनः सप्तार्चिर्दमोनाः शुक्रचित्रभानुर्विभावसुः शुचिरप्पितमोर्वस्तु वाडवो वडवानलः वह्निर्दो ज्वालकीला वञ्चिर्हेति शिखा स्त्रियां त्रिषु स्फुलिङ्गो अग्निगणा सन्तापः संजरप्समोः उल्कास्यानिर्गतज्वाला भूतिर्वसिदभस्मणेः शारो रक्षा च दावस्तु दवो वनहुताशनात् धर्मराजा पितृपतिः समवर्ती परेतराट् कृतान्तो यमुना भ्राता शमनो यमराट्यमः कालो दण्डदर्शाददेवो वैवस्वतो अन्तकः अराक्षसाकोर्णवक्रव्यात् क्रव्यादो रात्रिं चरो रात्रिचरः कुर्वरो निशात्मजा यातु धाना पुण्यजनो नैरतो यास्तु रक्षसे प्रचेता वरुणः पाशि यादसाम्पतिरपते श्वसनास्पर्शनो वायुर्मातरिश्चवासदागतैरिषदश्वो गन्धवो गन्धावाह निलाशुगाः समीरमारुत्मरुज्जगत्राणा समीरणा नभस्वत्वातपवना पवमाना प्रभञ्जनाः प्रकम्पनो महावाता। प्रकम्पनो महावातो झञ्झावातसवृष्टिका प्राणोपानसमानच्च उदानो व्यानु च वायवः। यदि प्राणो गोदेपानसमानुनाभिमण्डले उदानकण्ठदेशे स्याद्व्यानः सर्वशरीरगा शरीरस्थायि मेरम्भस्तरसीत्तुरस्यता जवोऽथ शीघ्रं त्वरितं लघु शिवं परं द्रुतं सत्वरं च बलं तूर्णम् अविलम्बितमाशुषा सततानारता शान्ता सन्तताविरतानिशं नित्यानवरताजुषिम् अप्यथातिशोभरा अतिवेलावृषात्यर्थातिमात्रोद्गाढनिर्भरं तीव्रे कान्तनितान्तानि गाढ बाढ दृढानि च क्लीबे शीघ्राधिसत्त्वे स्यात्कृष्वे सांसत्त्वगामि यत् कुबेरस्त्र्यम्बकशको यक्षराडगुविकेश्वरा मनुष्यधर्माधनदो राजराजो धनाधिपः किन्नरेशो वैश्रवणा पोलस्त्यो नर्वाहना यक्ष्यैकपिङ्गैलविराशीतपुण्यजनेश्वरः यस्योद्यानं चेत्रतं पुत्रस्तु नलकूबरा कैलासस्थानमलका पूर्विमान्पुष्पकम् स्यात्यन्नरः किं पुरुषत्वङ्गविदनयो मियुः निदर्नाशेव दर्भेद पद्मशङ्को धियो निधे महापद्मश्च पद्मश्च शङ्को मर्कच्छपो मुकुन्दकुन्दनीलाच्च खर्वश्च निधयो नवः इति स्वर्गवर्गः।